सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचर चमूः रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर प्रपन्न पारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं स्तु विल्लु त्री त्री श्लोकास् अकॉर्डिंग टू योर चॉइस पंकजवल्ली भगिनी I will recite 4, 5 and 6 of chapter 1. Atra Shura Maheshvasa Bhima Arjuna Samayudhi Yuyudhano Viratascha Drupadascha Maharatah Drishtaketuschekitanah Kashirajascha Viryavan Purujit कुंती भोजश्च शैव्यश्च नर पुंगवः युधामन्युश्च विक्रांत उत्तमोजाश्च वीर्यवान सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्तु भगिनी धन्यवादः पद्मा वेंकटेश्वरन भगिनी अन्ये च बवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकम् भलं भीष्माभिरक्षितं पर्याप्तं त्वितमेतेषां भलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि टेंथ श्लोक सेकेंड लाइन पर्याप्तं त्वितमेतेषां बलं भीमा भिरक्षितम् अस्तु भगिनी ललिता सीतारामन भगिनी चैप्टर श्लोक नंबर 42 43 44 संकरो नरकायैव पितरो येषां लुब्धपिण्डोदकक्रियाः दोषैरेदैः कुलग्नानां वर्णसंकरकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासः मनुष्याणां जनार्दन अस्तु भगिनि जयलक्ष्मी भगिनि Shloka number 22, 23 and 24.
यावदेत्थान् निरीक्षेहम् योद्धु कामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेहम् ययेतेऽत्र समागताः धार्थराष्ट्रस्य दुर्बुद्धेः युद्धे प्रियचिकीषवः सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाखेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् अस्तु भगिनि भगिनि कैन यू से इट सेकंड लाइन ऑफ श्लोक नंबर 22 कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे अस्तु भगिनि कृष्णलक्ष्मी भगिनि आम भगिनि श्लोक नंबर 29 30 एंड 31 सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे सोमहर्षश्च जायते गाण्डीवं संसते हस्तात् त्वक्चैव परिदह्यते न च शक्नोम्यवस्थातुम् भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रयोनुपश्यामि हत्वा स्वजनमाहवे अस्तु भगिनि शैला रामचन्द्रन् भगिनि अथ प्रथमोऽध्यायः अर्जुन विषादयोगः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत संयय संयय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तथा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यमहतीं च मोम् व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अस्तु भगिनि उषा सुनील भगिनि 4, 5 and 6 श्लोकास् अत्र शूरा महेश्वासाः भीमार्जुन समायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिबोधश्च शैब्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः क्षम्यतां सेकेण्ड् लैन् भगिनी केन् यू रिसैट् फिफ्त् श्लोक सेकेण्ड् लैन् अगेन् ओके पुरुजित् कुन्ति भोजश्च शैब्यश्च नरपुङ्गवः अस्तु भगिनि धनलक्ष्मी भगिनि यस् भगिनि 9 10 and 11 अन्ये च बहवः शूराः मथर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्ध विशारदाः अपर्याप्तं तदस्मागं बलं भीष्मा भिरक्षितं
पर्याप्तं द्युतमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि. अस्तु भगिनि. सुधा रविशंकर भगिनि, श्लोका नंबर 3, 4 and 5. पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं च मूं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता. अत्र शूरा महेश्वासाः भीमार्जुनसमायुधि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित्कुन्तिभोजश्च शैभ्यश्च नरपुङ्गवः. पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं च मूं. व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता. अस्तु भगिनि. ए कविता भगिनि. आं भगिनि, नमस्ते भगिनि. I'm going to recite Sloka 4, 15 and 21. Atra shura maheshvasah bhimarjuna samayudhi yuyudhano viratascha drupadascha maharathah panchajanyam hrishikeshah देवदत्तं धनञ्जयः पौण्ड्रं धत्मौ महाशङ्खं भीमकर्मा मृकोदरः हृषीकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत. धन्यवाद भगिनी. फर्स्ट लाइन ऑफ द श्लोक नंबर 21 भगिनी, कैन यू रिसाइट द फर्स्ट लाइन ऑफ श्लोक नंबर 21? आम भगिनी. हृषीकेशं तदा वाक्यं इदमाह महीपते. अस्तु भगिनी. आर उषा भगिनी, श्लोक नंबर 20, 21, 22. अथ व्यवस्थितां दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः. ऐ एम आर उषा भगिनी. हां भगिनी, कैन यू रिसाइट इट अगेन, इट वाज ब्रेकिंग. श्लोक नंबर 20. अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्र सम्पाते धनुरुद्यम्य पाण्डवः हृषीकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापय मेच्युत यावदेतान् निरीक्षेहं योद्धुगामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे. अस्तु भगिनि.
जय अनुराधा भगिनी श्लोका नंबर 8, 9 and 38 भवान भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमधत्तिस्तथैव च अन्ये च बहवः शूराः मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः यद्यप्येतेन पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् भगिनी किं रसे द 8th श्लोक आगे भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अस्तु भगिनि पंकजा तुलसीराम भगिनि श्लोक नंबर 6, 7 and 8 ओके युधामन्युश्च विक्रांतः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अस्तु भगिनि धन्यवादः जस्ट् गिव् मी अ मिनिट् अस्तु द डिवोटीस् विच् आर् गोयिङ्ग् टु द नेक्स्ट् राउण्ड् आर् धनलक्ष्मी भगिनी शैला रामचंद्रन भगिनी सुधा रविशंकर भगिनी कृष्णलक्ष्मी भगिनी ललिता सीतारमन भगिनी पंकजा तुलसीराम भगिनी आर उषा भगिनी उषा सुनील भगिनी जयलक्ष्मी भगिनी जय अनुराधा भगिनी डिडंट मेक एनी मिस्टेक्स अस्तु धन्यवाद Tomorrow, for the round, I'll just announce in the group how it is going to be. Or tomorrow, when we meet, I'll just see it. Hello. So be ready with anything. Ma'am, hello.